श्रीरामो दन्ते युद्धकाण्डः श्लोकम्स् 21-25 for practice purpose. युद्धं त्यक्त्वा ततः सर्वैः वानरैः स परिवृतः दुःखितो हनुमांस्तत्र यत्र रामो व्रजल्लघु युद्धं त्यक्त्वा ततः सर्वैः वानरैः स परिवृतः दुःखितो हनुमांस्तत्र यत्र रामो व्रजल्लघु उपगम्याब्रवीद्रामं हनूमान्निखिलं तदा श्रुत्वा वृत्तान्तमखिलं रामो मोहमवापसः उपगम्याब्रवीद्रामं हनूमान्निखिलं तदा श्रुत्वा वृत्तान्तमखिलं रामो मोहमवापसः विभीषणोऽथ सम्प्राप्य दृष्ट्वा रामं च मूर्छितं विषण्णान् वानरान् वाचा सान्त्वयन्निदमब्रवीत् विभीषणोऽथ सम्प्राप्य दृष्ट्वा रामं च मूर्छितं विषण्णान् वानरान् वाचा सान्त्वयन्निदमब्रवीत् मिथ्याविषादं सन्त्यज्य जगन्नायक हे प्रभो शृणु मे विहितं वाक्यं ज्ञात्वा रावणिमानसम् मिथ्याविषादं सन्त्यज्य जगन्नायक हे प्रभो शृणु मे विहितं वाक्यं ज्ञात्वा रावणिमानसम् दुरात्मना कृता माया राक्षसेन्द्रसुतेन वै निकुम्भिलायां होमं तु कर्तुं तेनाधुना किल दुरात्मना कृता माया राक्षसेन्द्रसुतेन वै निकुम्भिलायां होमं तु कर्तुं तेनाधुना किल